तापत्रय विनाशाय श्री कृष्णाय वयं नमः। अथ चतुर्थोध्यायः। हे भगवान श्री कृष्ण, कल मैंने आपको तृतीय अध्याय तक संस्कृत में मूल पाठ सुनाया। आज चतुर्थ अध्याय आरंभ करने जा रहा हूँ। आप सावधान होकर ध्यान पूर्वक सुनिएगा। सूत उवाच अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिमलौकिकीं निजलोकं परित्यज्य भगवान् भक्तवत्सलः वनमाली घनश्यामः पीतवासा मनोहरः कांची कलापरुचिरो लसन् मुकुटकुण्डलः त्रिभंग ललितश्चारु कौस्तुभेन विराजितः कोटिमन्मथ लावण्यो हरिचंदन चर्चितः परमानंद चिन्मूर्तिर्मधुरो मुरलीधरः आविवेश सुभक्तानां हृदयान्य मलानि च वैकुंठवासिनो ये च वैष्णवा उद्धवादयः तत्कथा श्रवणार्थं ते गूढ़रूपेण संस्थिता तदा जय जय रावो रसपुष्टिर्लौकिकी चूडप्रसूनवृष्टिश्च मुहुः शङ्करवोऽप्यभूत् तत्सभा संस्थितानां च देहगेहात्मविस्मृतिः दृष्ट्वा च तन्मयावस्थां नारदो वाक्यमब्रवीत् अलौकिकोऽयं महिमा मुनीश्वरः सप्ताहजन्योद्विलोकितो मया मूढाशरा ये पशुपक्षिणोऽत्र सर्वेऽपि निष्पापतमा भवन्ति अतो न लोके ननु नास्ति किञ्चित् चित्तस्य शोधाय कलौ पवित्रम् अघौघविध्वंसकरं तथैव कथा समानं भुवि नास्ति चान्यत् के विशुध्यन्ति वदन्तु मह्यं सप्ताहयज्ञेन कथामयेन कृपालुभिर्लोकहितं विचार्य प्रकाशितः कोऽपि नवीनमार्गः। कुमारा ऊचु ये मानवाः पापकृतस्तु सर्वदा सदा दुराचाररता विमार्गकाः क्रोधान्विदग्धाः कुटिलाश्च कामिनः सप्ताहयज्ञेन कलौ पुनन्ति ते सत्येन हीनाः पितृमातृदूषकाः तृष्णाकुलाश्चाश्रमधर्मवर्जिताः ये दाम्भिकामत्सरिणोऽपि हिंसकाः सप्ताहयज्ञेन कलौ पुनन्ति ते पञ्चोग्रपापाश्छलछद्मकारिणः क्रूराः पिशाचा इव निर्दयाश्च ये ब्रह्मस्वपुष्टा व्यभिचारकारिणः सप्ताहयज्ञेन कलौ पुनन्ति ते कायेन वाचा मनसा पिपातकं नित्यं प्रकुर्वन्ति शठाहटेन ये परस्वपुष्टा मलिना दुराशयाः सप्ताहयज्ञेन कलौ पुनन्ति ते अत्र ते कीर्तयिष्याम इतिहासं पुरातनं यस्य श्रवणमात्रेण पापहानिः प्रजायते तुङ्गभद्रातटे पूर्वम् अभूत् पत्तनमुत्तमं यत्र वर्णाः स्वधर्मेण सत्यसत्कर्म तत्परा आत्मदेवः पुरे तस्मिन् सर्ववेदविशारदः स्तौतस्मार्तेषु निष्णातो द्वितीय एव भास्करः भिक्षुको उत्तमान् लोके तत्प्रिया धुन्दुली स्मृता स्ववाक्यस्थापिका नित्यं सुन्दरी सुकुलोद्भवा लोकवार्तारता क्रूरा प्रायसो बहुजल्पिका शूरा च गृहकृत्येषु कृपणा कलह प्रिया एवं निवसतो प्रेम्णा दम्पत्यो रममाणयो अर्थाः कामास्तयोरासन्न सुखाय गृहादिकं पश्चात् धर्माः आरब्धाः ताभ्यां सन्तानहेतवे गोभूहिरण्यवासांसि दीनेभ्यो यच्छतः सदा नानार्थं धर्ममार्गेण ताभ्यां नीतं तथापि च न पुत्रो नापि वा पुत्री ततश्चिन्तातुरो भृशन् एकदा स द्विजो दुःखात् गृहं त्यक्त्वा वनं गतः मध्याह्ने दिशतो जातस्तडागं समुपेयवान् पीत्वा जलं निसन्नस्तु प्रजा दुःखेन घर्षितः मुहूर्तादपि तत्रैव सन्न्यासी कश्चिदागतः दृष्ट्वा पीतजलं तं तु विप्रो यातस्तदन्तिकम् नत्वा च पादयोस्तस्य निःश्वसन् संस्थितः पुरः यतिरुवाच कथं रोदिसि विप्रत्वं का ते चिन्ता बलीयसि वदत्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणं। ब्राह्मण उवाच किं ब्रवीमि ऋषे दुःखं पूर्वपापेन सञ्चितं मदीयाः पूर्वजास्तोऽयं कवोष्णमुपभुञ्जते मद्दत्तं नैव गृह्णन्ति प्रीत्या देवा द्विजातयः प्रजा दुःखेन शून्योऽहं प्राणांस्त्यक्तुमिहागतः दिग्जीवितं प्रजाहीनं दिग्ग्रहं च प्रजां विना दिग्धनं चानपत्यस्य दिक्कुलं सन्ततिं विना पाल्यते या मया धेनुः सा वन्ध्या सर्वथा भवेत् यो मया रोपितो वृक्षः सोऽपि वन्ध्यत्वमाश्रये यत्फलं मद्गृहायातं तच्च शीघ्रं विनश्यति निर्भाग्यस्यानपत्यस्य किमतो जीवितेन मे इत्युक्त्वा सर्वरोदोच्चैस्तत्पार्श्वं दुःखपीडितः तदा तस्य देश्चित्ते करुणाभूद्गरीयसी तद्भालाक्षरमालां च वाचयामास योगवान् सर्वं ज्ञात्वा यदि पश्चात् विप्रमुचे सविस्तरं यतिरुवाच मुञ्चाज्ञानं प्रजारूपं बलिष्ठा कर्मणो गतिः विवेकं तो समासाद्य तेन संसारवासना
सर्वप्रमया तेद्य प्रारब्धं तु विलोकितं सप्तजन्मवधा सप्तजन्मावधितो पुत्रो नैव च संतते सगरो दुःखम् अवापांगः पुरा तथा रे मुञ्चात्य कुटुम्बाशां सन्न्यासे सर्वथा सुखं। ब्राह्मण उवाच विवेकेन भवेत् किन्मे पुत्रं देहि बलादपि नो चेत् त्यजाम्यहं प्राणांस्त्वदग्रे शोकमूर्छितः पुत्रादिसुखहीनोऽयं सन्न्यासः शुष्क एव हि गृहस्थः सरसो लोके पुत्रपौत्रसमन्वितः इति विप्राग्रहं दृष्ट्वा प्राग्ब्रवीत् स तपोधनः चित्तकेतुर्गतः कष्टं विधिलेखविमार्जनात् न यास्यसि सुखं पुत्राद् यथा दैव हतोद्यमः अतो हठेन युक्तोऽसि यर्थिनं किं वदाम्यहम्। तस्याग्रहं समालोक्य फलमेकं स दत्तवान् इदं भक्षय पत्न्या त्वं ततः पुत्रो भविष्यति सत्यं शौचं दया दानम् एकभक्तं तु भोजनं वर्षावधिस्त्रिया कार्यं तेन पुत्रोऽति निर्मलः। एवमुक्त्वा एव योगी विप्रस्तु गृहमागतः पत्न्याः पाणौ फलं दत्त्वा स्वयं यातस्तु कुत्रचित् तरुणी कुटिला तस्य सख्यग्रे चरुरोधः अहो चिन्तामोत्पन्ना फलं चाहं न भक्षये फलभक्षेण गर्भस्यात् गर्भेणोदर वृद्धिता स्वल्पभक्षं ततो शक्तिर्गृहकार्यं कथं भवेत् दैवाद्धाटी व्रजेत् ग्रामे पलायेत् गर्भिणी कथं शुकवन् निवसेत् गर्भस्थं कुक्षे कथम् उत्सृजेत् त्रियक्षेदागतो गर्भस्तदा मे मरणं भवेत् प्रसूतौ दारुणं दुःखं सुकुमारी कथं सहे मन्दायां मयि सर्वस्वं विनान्दा संहरेत् तदा सत्यशौचादि नियमो दुराराध्यस्तदश्यते लालने पालने दुःखं प्रसूतायाश्च वर्तते वन्द्या वा विधवा नारी सुखिनी चेति मे मति एवं कुतर्कयोगेन तत्फलं नैव भक्षितं पत्या पृष्टं फलं भुक्तं चेति कयेतम् एकदा भगिनी तस्यास्तद्ग्रहं स्वेच्छया गता तदग्रे कथितं सर्वं चिन्तयं महती मे दुर्बला तेन दुःखेन यनुजे करवाणि किं सा ब्रवीन् मम गर्भोऽस्ति तं दास्यामि प्रसूतितः तावत् कालं सगर्भे वा गुप्ता तिष्ठ गृहे सुखं वित्तं त्वं मत्पतेर्यच्छ स ते दास्यति बालकम् षाण्मासिको वृतो बाल इति लोको वदिष्यति तं बालं पोषयिष्यामि नित्यमागत्य ते गृहे फलमर्पय धेन्वै त्वं परीक्षार्थं तु साम्प्रतं तत्तदाचरितं सर्वं तथैव स्त्री स्वभावतः अथ कालेन सा नारी प्रसूता बालकं तदा आनीय जनको बालं रहस्ये धुन्दुलीं ददौ तया च कथितं भर्त्रे प्रसूतः सुखमर्भकः लोकस्य सुखमुत्पन्न मात्मदेव प्रचोदयात् ददौ दानं द्विजातिभ्यो जातकर्म विधाय च गीतवादित्रघोषो भूत् तत्त्वारे मंगलं बहु भर्तुरग्रे रविद्वाक्यं संयम नास्ति कुचे मम अन्यस्तन्येन निर्दुग्धा कथं पुष्णामि बालकं मत्स्वसुश्च प्रसूताया मतो बालस्तु वर्तते तामाकार्यगृहे रक्षा सा तेवं पोषयस्यति पतिना तत्कथं सर्वं पुत्ररक्षणहेतवे पुत्रस्य धुन्दुकारीति नाम मात्रा प्रतिष्ठितं त्रिमासेन्द्रगते चाथ साधेनुः सुसुवेर्भकं सर्वाङ्गसुन्दरं दिव्यं निर्मलं कर्कप्रभम् दृष्ट्वा प्रसन्नो विप्रस्तु संस्कारान् स्वयमादधे मत्वाश्चर्यं जनाः सर्वे दिदक्षार्थं समागता भाग्योदयोऽधुना जात आत्मदेवस्य पश्यत धेन्वा बालः प्रसूतस्तु देवरूपीति कौतुकं न ज्ञातं तद्रहस्यं तु केनापि विधियो गतः गोकर्णं तं सुतं दृष्ट्वा गोकर्णं नाम चाकरोत् कियत्कालेन तौ जातं तरुणौ तनया बभौ गोकर्णः पण्डितो ज्ञानी धुन्धुकारी महाखलः स्नान शौच क्रियाहीनो दुर्भक्षी क्रोधवर्धिता दुष्परिग्रहकर्ता च स्वहस्तेन भोजनं चौरः सर्वजनद्वेषी परवेश्म प्रदीपकः लालनायार्भकान् धृत्वा सत्यः कूपे निपातयत् हिंसकः शस्त्रधारी च दीनान्धानां प्रपीडकः चाण्डालाभिरतो नित्यं पाशहस्तः स्वसङ्गतः तेन वेश्याकुसङ्गेन नित्यं वित्तं तु नासितम् एकदा पितरौ ताड्य पात्राणि स्वयमाहरत् तत्पिता कपणः प्रोच्चे धनहीनोरुरोधः वन्द्यत्वं तु समीचीनं कुपुत्रो दुःखदायकः क्व तिष्ठामि क्व गच्छामि को मे दुःखं व्यपोहयेत् प्राणांस्त्यजामि दुःखेन हा कष्टं मम संस्थितं तदानीं तु समागत्य गोकर्णो ज्ञानसंयुता बोधयामास जनकं वैराग्यं परिदर्शयन् असारः खलु संसारो दुःखरूपी विमोहकः सुतः कस्य धनं कस्य स्नेहवान् ज्वलते निशम् न चेन्द्रस्य सुखं किञ्चन न सुखं चक्रवर्तिनः सुखमस्ति व्यक्तस्य मुनिरेकान्तजीविनः मुञ्चा ज्ञानं प्रजारूपं मोहतो नरके गति निपतिष्यति देहोऽयं सर्वं त्यक्त्वा वनं व्रज
तद्वाक्यं तु समाकर्ण्य गन्तुकामः पिता ब्रवीत् किं कर्तव्यं वने तात तत्त्वं वद सविस्तरम् अन्धकूपे स्नेह पाशे बद्धः पङ्गुरहं सठः कर्मणा पतितो नूनं मामुद्धर दयानिधे। गोकर्ण उवाच देहेऽस्ति मांसरुधिरे विमतिं त्यजत्वं जायासुतादिषु सदा ममतां विमुञ्च पश्यादिशं जगदिदं क्षणभङ्गनिष्ठं वैराग्यरागरसिको भव भक्तिनिष्ठा धर्मं भजस्व सततं त्यज लोकधर्मान् सेवस्व साधुपुरुषान् जहि कामतृष्णाम् अन्यस्य दोषगुणचिन्तनमासु मुक्त्वा सेवा कथारसमहो नितरां पिबत्वम् एवं सुतोक्तिवसतोऽपि गृहं विहाय यातो वनं स्थिरमतिर्गतषष्टिवर्षः युक्तो हरेरनुदिनं परिचर्ययासौ श्रीकृष्णवापनियतं दशमस्य पाठात्। ओम इति श्री पद्म पुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये विप्रमोक्षो नाम चतुर्थः। श्रीकृष्णार्पणमस्तु।